ಅತ್ತ ಬಾಗಿಲ ಅಡ್ಡ ಇಲ್ಲಂಗಾಂದ್ರ ರಚನ ಪಡ್ರೆ ಗುರು ಶ್ರೀಪತಿ ಶಾಸ್ತ್ರಿ ದ್ವಾರಕನಗರಾಂಟು ಶ್ರೀಕೃಷ್ಣ ದೇವಾಧಾರದು ಸಾರೋನುಣೆ शी तञ्चाशी यौनुराशी दूरि दं चल मेलु सन्तल भारी पङ्गडु बागिल भरि रब्भुनु वाट बन्धु विचार सौभद्र कृष्ण देवाणी वेरतु नाशीकृष्ण उल्लैन बाईलेच्या संगता फुल्ले नवचो नका तुझणी हे कुल्लणे अस मुका या लोकांतून चाललून जी चालती तुका हवे सांगू नका कळलोची तू हक्कडई तुवे म्हणलं सोची प्रपंच हवे मगिल्ल गिल्ल एक लविन हवसु न बागिल दयते रुन्दिना श्रीकृष्ण ओयि मासौ भद्रे चोद्येकयेन्तु कायिन्दल्लमज्जणि सङ्गतणासहाय कर्णसुज्जणि दैनणु मणुदायते मल्लं कोणी औराणि कायनान दल्ल तुत्थलनोय दल्लखन्न तुलदाय दल्लसहारमानुवराय वाठ सोडिन्ना सौभ

ैरयि च तु हक्कसम्मतदारदल्लेरि देनुमाण विचारि पळे तु बागिलारि टो दयदे श्रीकृष्ण पळ्ळम्बामुक्का विसरुन्ते तु वे मल्ल दल्लो बुडासुवत ಕಳಿ ಪಲ್ಲ ಲವಲ್ಲವು ಮಜ್ಜರಿ ಬಾಕಿ ದಲ್ಲ ಏಕ ಅಣಿ ಸಾಧ್ಯದಂತ ಶಿಂಚಿ ಅಠಾಯೆ ಮಣಿಗಂ ಕಿಲ್ಲಲಿ ಪೈಂದಣ ಪಯಸ ಮದಲ್ಲೆ ಲವ್ನು ಪಡೋನು ಸಮ್ಮತದಲ್ಲ

या पैकिथण्टु कुन्दुयाकनहक्कडै बहुचन्तु दंसल्लैरमुक्कमनान्दयाकैहोडना होडना तुंसानु यन् दीना श्रीकृष्ण स्वं नारिङ्गारङ्गा शरगा ल्नावीये की, की हाड्या कसङ्गु मु की सुीन ते दल्लम्बाकी अनि कश्यकी कविसन् हडैरतुर्ु एपरबागिलाट सोडि मासौभद्रसु कप्पडाडो दो निवे दोनी सासरव कणे थम्भै मुळ्ळे राशिदि सरिसो कण् उणे पणकायेना संकर स करे उणे कायदैने कासुकार्य का न तु मुक्कमो सुदेव पावसरजि मनान्तु वञ्चनना सममतेन ये पर दल्लङ्कार्य सङ्गतिपळ्यावेता नामजम् धैर्य काये न तु कायिताये होडाश्चर्य अशं सुकर्य सतदो लोकान्नाय समस्तवैभवकुणुदल्लवस्तु हक्कडतुलाचि विचित्रये तु वेऽसमनुन्नला पाठसोणि मासौभद्रम् अण्णा तु जणिहावकश्यनु मनु मुक्काकण्णा संज्ञाकताय सङ्गनस तु सुण्णा दल्लिरि मज्जये दुर्भाग्य नु बदले कनोये कण्णु कण्णु विसारतु व्यजाु मत्तिलि दुवया लोकान्तु तु तिलिसूनदौनु मनातु वञ्चनना समळि वाटसोड्र श्रीकृष्ण इत्थं माये एकविषयसंज्ञातुकायि नुमानकी सङ्गति प्राळ्या वेत्तना समयेकी दल्लीलेते अत्त निश्चयदारयि अनुमाननैकी सदच सङ्गति ग्रहितिफुल्लनयित्तयेरनुकळपकसन्दैनति धूवते वचनये कनिरर्थदौन्दलमणपनकते पाठसोडिं मासौभद्री पूतू दल्लेरिया भूलोकाकरावो दो दिने सज्जनाङ्क पालिपुनो प्रख्याति दो बहुवर्षाक दल्लेरि धुवती तु त्व बैलुयेक भीतिपूर्वकवचन जनाञ्च पुल्लेन पातपोडिदेवोनुबैलसमेतवेत्तनसोड्रं वालिल दयदे रुन्दिना श्रीकृष्ण दल्लं दल्लेरिमुकादौ

नाक संशय ल्लदेव दल्लेरि वाटसोटिं सौभद्री या समोहा तु जनाकये वचनगुडासुदौ रबदाये सङ्गिल्लवासुदेवे न मुक्काये उल्लणे माणना न्दसो नै परिहास्य न ये या सभा मध्यान्तु दिल्भासते श्रीकृष्णदेवेन श्री सदा शिव सूर्यशिकमलासना कतिवे श्रीकृष्ण मङ्गलगुणपरी देवाक शोभन शोभनशुभमङ्गलरूक्मिणीक पावन नित्यमङ्गल श्रीकृष्णाक परमपुरुषाक मङ्गलातिकृपाकराकुरङ्गलोचन केशवा कविहङ्गवाहनमुरमथन मातङ्गवरद महानुभावाक i